ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवादरात्तात् सदतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं ततो जायते सर्वं जगदिदं त्वतस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास् त्वं ब्रह्म भूर्भुवस्वरं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एततं मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दुरुत्तररूपम् नादसन्धानं संहिता संधिः सैषा गणेश विद्या गणक ऋषिः निःसृत गायत्री छन्दः गणपतिर्देवता। ओम गम गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमुकुशधारिणं हृदयं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टयादौ। ये आपकी आवाज नहीं आ रही। मूर्तये नमो नमः। दीदी जय आपकी श्री आवाज कृष्ण। दीदी आपकी आवाज गई थी। एक फिर से एक बार बोलिए, एकदंत चतुर्हस्त। अच्छा। जी जी भैया। एकदन्तं चतुर्हस्तं पाशमकुशधारिणं हृदयं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टयादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लंबोदराय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अब त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्।
त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदिदं त्वत्तो जायते सर्वै जगदिदं त्वत्तस्तिष्ठति सर्वै जगदिदं त्वयि लयमेष्यति सर्वै जगदिदं त्वयि त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारस्थोऽसि नित्यं त्वं शक्तित्रयात्मक त्वां योगिनो जायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलस्तं तारेण रिक्तम् एतत् तवनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकृषि निचिद्रगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तै चतुर्हस्तं पाशमङ्कुशधारिणं हृदय च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूतैः च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थूलम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः जय श्री कृष्ण जय श्री कृष्ण. विजयाताई पाटील. हो दादा बोलते. जय श्री कृष्ण. जय श्री. ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलिदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि अवत्माम अववक्तारम अवश्रोतारम अवदातारम अवधातारम अवानुचानवम शिष्यम अवपश्चातात अवपुरस्तात अवोत्तरातात अवदक्षिणार्धात अवचोदार्धात अवाधरार्धात अवसर्वतो मां पाहि पाहि समांतात त्वं वाङ्मयस्त्वं चिन्मयः त्वं नन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदादीन् तत्त्वजायते सर्व जगदादीन् तत्त्वतिष्ठति सर्व जगदादीन् लयिष्मेष्यति सर्व जगदादीन् त्वयि प्रत्येति त्वां भूमिरापो नलो निलो नभाः त्वं च तत्कर्तारिः त्वं गुणात्रयातीह त्वं देहात्रयातीह त्वं कालात्रयातीह त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तितयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वम् इन्द्र त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवस्वः गणादि पुरोमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारं परतर परतर हा अर्धेनुस्थितं तारेण वृत्तम् एतत्तत्त्वं मनुष्यरूपं गकारं पूर्वरूपम् आकारं मध्यरूपम् अनुस्वारं नित्यरूपं बिन्दुरुत्तरुत्तम नादसंज्ञाः संधिदेहा संधिहा शेषा गणेशविद्या गणऋषिः छंद गायत्री छंद हा गणपती देवता. ओम ग गणपते नमः.
एकदन्ताय विघ्नहे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तै चतुरस्तं पाशमङ्कुशं धारिणं ददै च वरदै हस्तैर्बिर्भाणं मूषकध्वजं रक्तं लम्बोदरशूपकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुलिप्तदेव जगत्कारणमुच्यते। आविर्भूतै च सृष्ट्यादौ प्रकृते पुरुषात् तत्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वराः। नमो वात्रपते नमो गणपते नमः परमपते नमस्ते सुलंबोदर एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। कृष्णा दीदी कपूर। अब बात ही करना सुनो। जय श्री कृष्ण। जय श्री कृष्ण दीदी। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखिल विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं हृदं वच्मि सत्यं वच्मि अव अवत्वां माम अवक्ताराम अवशोताराम अवदाताराम दाताराम धाताराम अनुचानामव शिष्यम अपश्चातात अपुरस्तात उत्तरातात अवदक्षिणातात अवचोर्ध्वातात अव अवधरातात सर्वतो मां पाहि पाहि समन्तात त्वांग त्वांग में यस त्वांग वांग में यस त्वाम चिन्मयः त्वां मानंद मा यस त्वां ब्रह्ममय त्वं सच्चिदानंदित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञान में विज्ञान में होसि त्वं जगदीतं तत्व तत्वतो जायते त्वं जगदीतं तत् ततस्तिष्ठति त्वं जगदीतं त्वयि लेमेष्यति त्वं जगदीदं त्वयि प्रत्येति त्वं भूमिरपो नलो नीलो नभः त्वं चात्वारि वाक्पदानि त्वं गुणात्रायतीते त्वं देहे त्रायतीते त्वां कालत्रायतीते त्वां मूलाधारो स्थितोऽसि नित्यं त्वां शक्तित्रयात्मकः त्वां योगिनो ध्यायति नित्यं त्वां ब्रह्म त्वं विष्णुस्त्वं रुद्रास्त्रम् इन्द्रास्त्रम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्रं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्यं वरदादिं तदनन्तरम् अनुस्वारः परतराः अर्धेन्दुलासितं तारण्रुद्धम् एतत्त्वं मनुस्वारं रूपं गकार पूर्वं रूपम् आकारो मध्यमरूपम् अनुस्वारश्चिन्त्य रूपं बिन्दुरुत्तर रूपं नाधस् संधानम संहिता संधि शेषाग्नेश विद्या गणगना कृषि नित्रिदा गायत्री छंदा गणपति देवता गणगनापते नमः एकदंताय विद्महे वक्रतुंडाय धीमे तन्नो दन्ति प्रचोदयात् एकदंताय चतुर्हस्तं पाशा मुन्कुशाधार्निं रक्तं चार्वर्दिन हस्तैर्विभ्रम मुष्कध्वजं रक्तं लम्बोदारं रूपकारं कारणकं रक्तावासासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमुच्युतम् आविर्भूत्यञ्च सृष्टा यदौ प्रकृतिः पुरुषोत्परमम् एवं ध्यायति यो नित्यं योगी योगिनां वराः। नमो वात्पते नमो गङ्गनापते नमो प्रथम पते नमस्तेस्तु लम्बोदराय कदन्ताय विघ्ननाशिने शिवासुताय श्रीवरदमूर्ताय नमो नमो। जय श्री
सुनंदा जय ताई, श्री हाँ, कृष्ण। जय श्री कृष्ण, घ्या. ओम ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मास्मि त्वं साक्षादात्मासि नित्यं ऋत्तं वच्मि सत्यं वच्मि अवत्वं माम अववक्तारम अवश्रोतारम अवदातारम अवधातारम अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवतरोत्तात् अवदक्षिणतात् अवचोर्ध्वतात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयं हा त्वम् आनन्दमयं त्वं ब्रह्ममयं हा त्वं सच्चिदानन्दादितयोऽसि त्वं प्रत्यक्षं ब्रह्मास्मि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयैलेमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि तं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारो स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं चन्द्रमासस्त्वं सूर्यस्त्वं चन्द्रमासस्त्वं ब्रह्म भूभुर्वस्वरम् गणादिं पूर्वमुच्चारे वर्णादि तदनन्तरम् अनुस्वारः परतरः लसितं तारेण रुद्धम् एतत्त्वं स्वरूपं गकारः पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वारः शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धि सैषा गणेशविद्या गणकऋषिः निःसृत गायत्री छन्दः गणपतिर्देवता ॐ गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्ते चतुर्हस्तं पाशं कुशधारिणं रद्दं च वरदं हस्ते बिभ्राणमुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिन देवै जगत्कारणं मुच्यतम् आविर्भूतं च सृष्टिवादो प्रकृतिः पुरुषात् परम् एवं ध्यायन्ति यो नित्यः स योगी योगिनो वरः एकदन्त नमो वातपते नमो गणपते नमो नमः प्रमथपते नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः जिजाबाई ताई, हो दादा. जय श्री कृष्ण दादा. जय श्री कृष्ण. ॐ नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं वृत्तवच्चिं सत्यवच्चिं अवत्वामम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुच्चानवमं शिष्यम् अवपश्चातात् अपुरस्तातात् उत्तरातात् अवदक्षिणातात् अवचोर्धातात् अवधरातात् सर्वतो मां पाहि पाहि समान्तात् त्वां वाङ्मयास्त्वचिन्मयः त्वामानन्दस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दोदितयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वज्ञानमयो विज्ञानमयोऽसि सर्वजगदितं तत्त्वजायते सर्वं जगदितं तत्त्वतिष्ठति सर्वं जगदितं त्वयि लयमेष्यति सर्वं जगदितं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वामूलाधारिं स्थितोऽसि नित्यं
त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वा कालत्रयातीतः त्वा मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मस्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं ब्रह्मस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम् गणादिपूर्वमुच्चारं वर्णादि तदनन्तरम् अनुस्वार त्वरतरः अर्धे दूलसितं तारेण्यरुद्वम् एततत्त्वं मनुष्यरूपं गकारा पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वार चान्तरूपं बिन्दुतरूपं नादासन्धानं संहिता सन्धिः शेष गणेश विद्या गणकऋषिः नुच्चर गायत्री छन्दः गणपति देवता ॐ गण गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुरहस्तं पाशकुशं धारिणं रजतवर्धं हस्तिर्भ्रान्नमुषकध्वज रक्तलम्बोदर शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तं रक्तपुष्पे सुपूजितं भक्तानुकम्पिं देव जगत्कार्यमुच्यतम् अविर्भूत्यार्च सृष्ट्यार्धो प्रकृते पुरुषोत्परमम् एव ध्यायन्ति यो नित्यस योगी योगिनावरः नमो व्रतपतये नमो गणपतये नमो प्रथमपतये नमस्ते तु अस्तु लम्बोदराय एकदन्ताय विघ्ननाशेने शिवसूताय श्रीवरदमूर्तये नमो नमः। दादा मी पूर्णिमा दीदी म्हणू का? हो म्हणा. ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदिदं तत्तो जायते सर्वै जगदिदं त्वत्तस्तिष्ठति सर्वै जगदिदं त्वयि लयमेष्यति सर्वै जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वायोगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम् गणादिं पूर्वमुच्चाय वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादत्सन्धानं संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निच्रुत गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तै चतुर्हस्तं पाशमङ्कुशधारिणं हृदय च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूतै च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं
स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्वं चिन्मयः त्वमानन्दमयस्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदन्तत्त्वस्तिष्ठति सर्वै जगदन्तत्त्वो जायते सर्वै जगदन्तत्त्वस्तिष्ठति सर्वै जगदन्तत्त्वयि लयमेष्यति सर्वै जगदन्त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो गणादिं पुरमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुरसीतं तारेण रुद्धम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकः ऋषिः निजृत् गायत्री छन्दः गं गण गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तै चतुर्हस्तं पाश्वं कुशधारिणं रथै च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृते पुरुषात् परम् एवै ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यं ऋतुं वच्मि सत्यं वच्मि
अवत्वां माम् अववक्तारम् अवरोधारम् अवधातारम् अवधातारम् अवानुचा नवविश्यम् अवपश्चात् अवपुरस्तात् अव उत्तरात् अवदक्षिणात् अवचौधात् अवाधा अव अवाधारात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्द त्वादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्ययोति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्यानि त्वं गुणात्रयातीतः त्वं देहात्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनौ ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मं भूर्भुवस्वरम् गणादिच पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्रम् एततव मनुष्यरूपं गकार पूर्वरूपम् अकार मध्यमरूपम् अनुस्वारश्चान्त रूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्धिः सैषा गणेश विद्या गणक ऋषिः निच्छुद्ध गायते छंद गणपति देवता ओं गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिं प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमकुशधारिणं रदं च वरदं हस्तौ बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूपकर्णकं रक्तवाससं गन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मुच्यतम् आविर्भूतं च सृष्ट्यार्धौ प्रकृतौ पुरुषात् परम् एवं ध्यायन्ते नित्यं स योगी योगिनं वरः एकदन्ते ॐ नमः व्रातपतये ॐ नमः गणपतये ॐ नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिन शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम गंगा